श्री गुरुभ्यो नमः हरि ओम। श्रीमद् भागवतम कैंटो टू द कॉस्मिक मैनिफेस्टेशन चैप्टर फोर द प्रोसेस ऑफ क्रिएशन। सूत उवाच वैया सखेर इति वच तत्वनिश्चयमात्मनः उपदार्यमतिं कृष्णे औत्तरेय सतीं व्यदात् आत्मजायासुतागार पशुद्रविण बन्धुषु राज्ये चाविकले नित्यं विरूढां ममतां चहौ पप्रच्छेमं ये वार्तं यन्मां पृच्छत सत्तमाः कृष्णानुभावश्रवणे श्रद्धदानो महामनाः संस्तां विज्ञाय सन्यस्य कर्मत्रैवर्गिकं चयते वासुदेवे भगवती आत्मभावं दृढं गतः। राजोवाच समीचीनं वचो ब्रह्मन् सर्वज्ञस्य तवानग तमो विशीर्यते मह्यं हरे कथयत कथां भूय एव विवित्सामि भगवान् आत्ममायया यतेदं सृजते विश्वं दुर्विभाव्यम् अधीश्वरैः यता गोपायति विभुर् यता संयच्छते पुनः यां यां शक्तिम् उपाश्रित्य पुरुषक्तिपरपुमान् आत्मानं क्रीडयन् क्रीडन् करोति विकरोति च नूनं भगवतो ब्रह्मन् हरेरद्भुतकर्मणः धुर्विभाव्यम् इवाभाति हविभिश्चापि चेष्टितम् यता गुणांस्तु प्रकृतेर्युगपत्क्रमशोऽपि वा बिभर्ति भूरिशस्त्वेकः कुर्वन् कर्माणि जन्मभिः विचिकित्सितं ये तन्मे ब्रवीतु भगवान् यता शाब्दे ब्रह्मणि निष्णातः परस्मिंश्च भवान् खलु। सूत उवाच इत्युपामन्त्रितो राज्ञा गुणानुकथने हरेः हृषीकेशम् अनुस्मृत्य प्रतिवक्तुं प्रचक्रमे।